वरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेवामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तार। ॐ शान्ति शान्ति शान्तिः। शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं धानः इत्युक्तशिक्षाध्यायः। सहनौ यशः सहनौ ब्रह्मवत्ससम् अतातः हिताया उपनिषत् व्याख्यास्यामः पञ्चस्वधिकरणेषु लोकमधिज्यौदिशमधिविद्यमधिप्रजमविद्युतः सन्तानम् इत्यादिजगम् अदादिविद्यं चार्यपूर्वरूपम् अन्तेवास्युत्तररूपम् सन्धिः प्रवचनगुं सन्तानात्मम् अतराघन पूर्वदयाभिहितः सुधं मे गोपाया आवहन्ति वितन्वाना वानासीरमात्मनः वासागुंसि मम कावस्य अन्नपाने च सर्वथा मे श्रियमावह लोमसां पशिभिः सह स्वाहा। आमायन्त ब्रह्मचारिणः स्वाहा जनेशानि स्वाहा श्रेयान्वत्सदोषानि स्वाहा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा। तस्मिन् सहस्रशाखे काकं त्वयि मृजे स्वाहा प्रवतायन्ति यतामासा अहर्जरम् मां ब्रह्मचारिणः धातरायन्तु सर्वदा नित्येन वाव सर्वे महीयन्ते मृत्युमा भुव इति वाव सर्वाणि ज्योतिगुंसि महीयन्ते भुव अयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके शस्तनयुवावलम्बते सेन्द्रयोनिः यत्रासौखे शान्तो विवर्तते विभोक्ष्य शीर्षकवान् भूरित्यज्ञौ प्रतिष्ठति भुव इति वायौ इत्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यं मन आनन्दम् समृद्धमृतम् इति प्राचीनयोग्योपास्वाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि भवोषधयो वनस्पतय आगुं सन्ति यत्पर्यर्प्रतिग्रहणं प्रतिगृह्णाति। ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्र ओमिति ब्राह्मणप्रवक्षन्नाह ब्रह्मोपाप्नवानीति मैवोपाप्नोति ऋतं च स्वाध्याय सत्यं च सने च स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय अग्निहोत्रं च स्वाध्याय प्रवचने प्रजादिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवसाराधीधरः तप इति तपो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्धितपस्तदैव अमृतमस्मि द्रविणगुं सुमेधा अमृत त्रिसङ्गोर्वेदानुवचनं वेदमनुजाचार्योऽन्देव शास्ति सत्यं वद धर्मं जर स्वाध्यायान्म प्रमतः आचार्याय प्रियन्दनमाहृत्य प्रजाधन्तं माव्यहत्सेत्सि न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं न प्रमदितव्यं स्वाध्यायो यथा ते तेरन् तथा तत्र वर्तेताः याज्ञादेषु तत्र ब्राह्मणा संवर्धिनः युक्ता आयुक्ताः अलुक्षा धर्मकामास्युः यथा ते। तथा तेषु वर्तेताः। एष आदेशः एष उपदेशः एषा वेदो उपनिषत् साधनं एवमुपादितव्यम् एवमुपैतदुवाक्यं मित्रशं वर्णः सन्नो भवद्वर्यमा। ॐ शान्तिः शान्तिः शान्तिः। भवतु सहनौ भुनक्तु सह वीर्यं करवावहै विनावतीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। पितात्मा सर्वौषधमुच्यते वैदेन्नमाप्नुवन्ति ये अन्नं ब्रह्मोपासते विभूतानां ज्येष्ठं तस्मात् तदमुच्यते। भूतानि जायन्ते जातान्यन्येन वर्धन्ते चिदभूतानि तस्मादन्नं तदुच्यत इति वा एतस्मादन्नरसमयाद् अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्ण एव तस्य पुरुषविदधां पुरुषविदः तस्य एव शिरः मानो दक्षिणपक्षः अपान उत्तरपक्षः आत्मा दिवीपुच्छं प्रतिष्ठा तत्प्राणं ब्रह्मोपासते भूतानामायुः तस्मात् सर्वायुधम् इति एव शारीर आत्मा यः पूर्वः।